ईएम आकाशवाणी समप्रति वार्ताः श्रुयन्तां प्रवाचकः नरेन्द्र दत्त सेमवालः आधौ मुख्य वार्ताः जम्मू कश्मीरस्य विधानसभा निर्वाचनस्य द्वितीय चरणस्य कृते प्रख्यापितया अधिसूचनाया सह एव नामांकन नामांकनपत्राणां प्रस्तुतीकरणं Samarabdham गुजरातराज्ये जलप्लावन विनाशस्य अनन्तरं साहाय्योद्धारस्य कार्याणि द्रतगत्या प्रचलन्ति प्रधानमन्त्री नरेन्द्रमोदी मुख्यमन्त्रिणा भूपेन्द्र पटेलेन सह द्रभाषमाध्यम संवादं कृत्वा यथासम्भवं साहाय्यं कर्त् वचनं दत्तवान् जम्मूकश्मीरस्य अवैध प्रवेश विरुद्ध अभियानयो त्रय आतंकिन हा मारिता हा। विषाक्खा पतनम् गुप्तचरिया प्रकरणम् राष्ट्रीय अन्वेषण विभागहा यह संपूर्णे देशे अनेकेशुस थानेशु अन्वेषणाभ्यानम् प्राचलत् अपिचा संपूर्णे देशे अद्या क्रिरादिवस्ता आचार्यते अथवा वार्ता हा विस्तरेणा भारतस्य निर्वाचन आयोगेन जम्मूकश्मीरस्य विधानसभा निर्वाचनस्य द्वितीय चरणस्य कृते अधिसूचना प्रख्यापिता अस्ति अनेन सह एव नामांकनपत्राणां प्रस्तुतीकरणं समारब्धम् नामांकनपत्राणां प्रस्तुतीकरणस्य अन्तिमतिथि अग्रिममासस्य पञ्चदिनांक अस्ति अग्रिमदिवसे च नामांकनपत्राणां परीक्षणं भविष्यति सितम्बर मासस्य नवदिनांक पर्यन्तं नामांकनस्य प्रत्यावर्तनम् अनुमतम् अस्ति अपि च सितम्बर मासस्य पञ्चविंशति दिनांके मतदानं भविष्यति अस्मिन् चरणे षण्मण्डलेष् षड्विंशति विधानसभाक्षेत्रेष् मतदानं भविष्यति गांदरबल श्रीनगर बडगाम राजौरी पूंछ रियासी च एतानि मण्डलानि सन्ति यत्र आचरिष्यते सर्वेभ्य चरण्य परिणामस्य से घोषणा अक्टूबर मसल चत भविष्यति। प्रधानमंत्री जलप्ला गुजरातराज्य जल प्लान विनाश्नत साहाोदार्स कार्यातगत्या प्रचलती प्रधानमंत्री नरेन्द्र मोदी अद मुख्यमंत्री भूपेन्द्र पटेल सह द्रभाष मध्यम संवाद कृत्वा जल प्लन प्रभावित प्रदेशष् समीक्षण कृतवा स सामान्य जीवनस्य पुन स्थापनार्थ जलप्लावितक्षेत्रेष् स्वच्छतां सार्वजनिक स्वास्थ्य कार्याणि च त्वरया कर्त् राज्यप्रशासनं निर्देशितवान् अत्रान्तरे भारतीय ऋत्विज्ञानविभागेन अद्य सौराष्ट्र कच्छ प्रदेशयो अत्यधिकवृष्टे पूर्वानुमानं व्यक्तीकृतमस्ति जम्मूकश्मीर जम्मूकश्मीरस्य क्पवाड़ा जनपदे नियन्त्रणरेखायां द्वयोहो भिन्नयोहो अवैध प्रवेश विरुद्ध अभियानयोहो पृथकयोहो संघर्ष द्वयोहो न्यूनति न्यूनम त्रयः आतङ्किनः मारिताः आतङ्कानां संदेहास्पद गतिविधिं विरुद्ध प्रतिक्रिया रूपेण सुरक्षाकर्मीभिः संयुक्त अभियानस्य आरम्भात् परम् परस्पर संघर्षं समारब्धम् जम्मू कश्मीर आरक्षी बलस्य आरक्षी महानिदेशकः आर आर स्वेनह इत्येशह आकाशवाणीम कथयत यतंगधर क्षेत्रे एकः आतंकी मारितः माछल क्षेत्रे च आतङ्किनौ मारितौ पाकिस्तानस्य नेतृत्वे जाते विशाखापत्तनं गुप्तचर्या प्रकरणं अधिकृत्य एकस्मिन् कठोरे कार्याचरणे राष्ट्रीय अन्वेषण विभागः यः सम्पूर्णे देशे अनेकेषु स्थानेषु अन्वेषणअभियानं प्राचालयत् राष्ट्रिय अन्वेषण विभाग इत्यस्य अनुसारं गुजरात कर्नाटक केरल तेलंगाना उत्तरप्रदेश बिहार हरियाणा राज्याणां षोडश स्थानेष् व्यापकान्वेषणाभियानं प्राचालयत विभागस्य दलै येषां परिसराणाम् अन्वेषणं कृतं तानि सर्वाणि सन्दिग्धगतिविधिष् सम्पृक्तानि आसन् यै भारते ग्प्तचर्याया गतिविधिभ्य पाकिस्ता धन प्राप्त वित्त मंत्रालय विंत्राल नवदश शत तमे प्रतिभूति अनुबंध विनियमन नियमे संशोधन कृतम सार्वजनिक भारतीय उद्योग संस्थन गिफ्ट इंडियन फाइनेंशियल सिस्टम कोड इत अर विनिमयन प्रकल्पे प्रतिभूत प्रत्यक्षेण सूचीबद्धं कर्तुं सौविध्यं प्राप्त वित्तमन्त्रालयस्य मतेन नूतनानि संशोधनानि भारतीयानां स्टार्टअप संस्थानानां कृते वैश्विक आर्थिकावसरान् सुलभतया प्रापयिष्यति अनेन भारतीयानां लाभं भविष्यति उद्योगसंस्थानानि अन्येष् वैश्विक विपणिष् अपि स्वस्य उपस्थितिं संवर्धयित् मार्गान् अन्विषयिष्यन्ति संस्कृत संस्करण आकाशवाणीत प्रसार्य समम्स अय कार्यक्रम आकाशवाणिया अंतर्जाटल डब्ल्यू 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 डॉट न्यूज ऑन ए आई आर डॉट जीओवी डॉट इन अथ न्यूज ऑन ए आई आर चल दूरभाषीय उपलब्धो भविष्यति केन्द्रीय पर्यावरण वन जलवाय् परिवर्तन राज्यमन्त्री कीर्तिवर्धन सिंह अद्य नवदिल्ल्यां एसोचएम पर्यावरण कार्बन सम्मेलनस्य उद्घाटनम् अकरोत् सम्मेलनस्य विषय सप्तत्युत्तर द्विसहस्रतमाब्दं पर्यन्तं शुद्ध शून्य कार्बनोत्सर्जनं प्राप्तुं तन्त्रस्य विकास इति सम्मेलनं सम्बोधयन् श्रीसिंहवर्य अवदत् यत् वायुग्णस्य पर्यावरणस्य च परिवर्तनम् अध्ना वैश्विक विषय अस्ति परन्त् देशम् अस्मात् प्रभावात् रक्षणाय सर्वकार अनेकान् उपायान् कुर्वन्नस्ति स अवदत् यत् सर्वकार सप्तत्युत्तर द्विसहस्रतमाब्दं पर्यन्तं श्द्ध शून्य कार्बनोत्सर्जनं संसाध्यते प्रधानमन्त्री प्रधानमन्त्री नरेन्द्रमोदीवर्यस्य विकसित भारतस्य संकल्पं साधयित् कार्य कुर्वन्नस्ति श्रीसिंहवर्य अवदत् यत् वैश्विक स्तरे वायुग्णं पर्यावरणं च प्रभावितं कुर्वतां समस्यानां समाधानम् अन्वेष्ट् वर्तमानकालस्य आवश्यकता अस्ति इति जलसंकटस्य ग्रामीण भारते तस्य प्रभावस्य च उल्लेखं कुर्वन् श्री अवदत् यत् जल जीवन मिशन योजनाया अन्तर्गतं निज समस्या सामप्य देश ग्रामीण भागष् जोना विश्षत कृष्का प्रसन्ना सीता सिंहवर्य अवदत दर्श पर्यावरण सामनाथ उद्योगा हितधारके आवश्यक समर्थन दात्कार प्रतिबद्ध अस्त स अवदत सम्मी परिणाम भविष्य नीत निर्धारित भविष्य अस्माकं संवाददातृणा संसूचितं यत् एकदिवसीये सम्मेलने सम्पूर्णदेशात् उद्योगानां शोधस्य पर्यावरण संघटनानां च प्रतिनिधय भागं भजन्ति अमेरिका अमेरिकायां इत्यस्य प्रकोपात् पञ्चाशतत अधिका रुग्णा नवसंख्याका जना च मृता इति ज्ञायते रोगनियन्त्रण निवारण केन्द्रेण प्रकाशितस्य नवीनतमस्य विवरणस्य अनुसारम् अष्टादश राज्येष् अस्य प्रकोपस्य सूचना प्राप्ता आहत्य सप्तपञ्चाशत् जना चिकित्सालये चिकित्सां प्राप्तवन्त एकादशोत्तर द्विसहस्रतमाब्दानन्तरं केंटलोप इत्यनेन सह सम्बद्धस्य लिस्टेरियोसिस इत्यस्य एष बृहत्तमः प्रकोप अस्ति लिस्टेरिया इति एकः प्रत्यास्थायि जीवाणु अस्ति यः सुतलभागेषु यथा मांसखण्डेष् खाद्यपदार्थेषु शैत्यकृत तापमाने च जीवितुं शक्नोति अद्य प्रात दिल्लीनगरे समीपस्थेषु क्षेत्रेषु च रिक्टर स्केल इत्यत्र पञ्चदशमलव सप्त परिमितस्य तीव्रताया भूकम्प अनुभूत राष्ट्रीय भूकंप विज्ञान केन्द्रेण भूकंप अधुना यावत् कस्यापि कस्या मृत्युर्वा सूचना न प्राप्ता अद्य राष्ट्रीय क्रीडा दिवस आचर्यते प्रसिद्ध हॉकी क्रीडक मेजर ध्यानचंद जन्म जयंत स्मरणावसरे प्रतिवर्षम अगस्त मासस्य नवविंशति दिनाङ्के अयम् दिवसः आचर्यते अस्मिन् अवसरे वरधापनानि प्रयच्छता प्रधानमन्त्रीणा नरेन्द्र मोदीना प्रोक्तं यत् सर्वकारः समर्थने प्रतिबद्धः अस्ति अपि च अधिकाधिकाः युवानः क्रीडितुं समर्थाः भवेयुः इति सुनिश्चितं करोति युवा कार्य क्रीडा मंत्री डॉक्टर मनसुख मांडविया अद प्रात मेजर ध्यानचंद राष्ट्रीय क्रीडांगणे मेजर ध्यानचंदि समर्तवान